ॐ नमो अरिहन्ताणम् ॐ नमो सीतार्णम् ॐ नमो आयर्याणम् ॐ नमो वचायाणम् नमो लोये सवसाहुणम् एसो पञ्चनमोकारो सर्वपावपनाशनो मङ्गलाणं च सर्वेसिं पठमं हावै मङ्गलं पठमं हावै मङ्गलम् भक्तामर प्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोविताणम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानां यसंस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतपूतिपठुभिः सुरलोकनाथैः स्तोत्रजगत्त्रितयचित्तहरेरुदारैः स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् बुद्ध्या विनापि विबुधार्चित्तपादपीठस् स्तोतुं समुद्यतमतिर्विगतत्रपोऽहम् बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्यः क इच्छति जनः सहसा ग्रहीतुम् वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्तेषमः सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनाक्रचक्रम् को वा तरेतुमलमं बुनिधिं भुजाभ्याम् सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्तः प्रीत्यात्मवीर्यमविचार्य मृगेन्द्रम् नाभेति किं निजशिशुः परिपालनार्थम् अल्पाश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरि कुरुते बलान् माम् यत्कोकिलः किल मधो मधुरं विरौति तच्चाम्रचारुकलिका निकरैकहेतुः त्वत्संस्तवेन भवसन्ततिसन्निबद्धम् पापं शनाचयमुपैति शरीरभाजाम् आक्रान्तलोकमलिनीलमशेष
समाशु सूर्यांशु भिन्नमिव शैर्वरमन्धकारम् मत्वेति नाथ तव संस्तवनं मयेद माराभ्यते तनुधियापि तव प्रभावात् चेतो हरिष्यति सतां नलिनी दलेषु मुक्ताफल द्युतिमुपैति ननूदबिन्दुः आस्तां तवस्तव नमस्तसमस्ततोषम् त्वत्सङ्खथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी नात्यद्भुतं भुवनभूषण भूतनाथ भूतेर्गुणैर्भुवि भवन्तमभीष्टुवन्तः तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं यैहनात्मसमं करोति दृष्ट्वा भवन्तमनिमेषविलोकनीयम् नान्यत्र तोषमुपयाति जनस्य चक्षुः पित्वापयः शशिखरद्युतिदुग्धसिन्धोः शारं जलं जलनिधेरसितुं क इच्छेत् यैषान्तरागरुचिभिः परमाणुभिस्त्वम् निर्मापितस्त्रिभुवनैकललामभूत तावन्त एव खलु तेऽप्यनवः पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति वक्त्रं क्व ते सुरनरोरगनेत्रहारी निशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् सम्पूर्णमण्डलशशाङ्ककलाकलाप शुभ्रागुणास्त्रिभुवनं तव लङ्घयन्ति ये संश्रिता श्रीजगदीश्वरनाथमेकम् कस्तान्निवारयति सञ्झरतो यथेष्टम् चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गम् कल्पान्तकाल
मरुताचलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित् निर्धूमवर्तिरपवर्जिततैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि गम्यो न जातु मरुतां चलिताचलानां दीपोपरस्त्वमसि नाथ जगत्प्रकाशः नास्तं कदाचिदुपयासि न राहुगम्यः स्पष्टीकरोषि सहसा युगपज्जगन्ति नाम्भोधरोधर निरोध महाप्रभाव सूर्यातिशायि महिमासि मुनीन्द्रलोके नित्योदयं दलितमोहमहान्धकारम् गम्यं न राहुवदनस्य न वारिदानाम् विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयच् जगत्पूर्वशशाङ्कबिम्बम् किं शर्वरीषु शशिना हि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमसु नाथ निष्पन्नशालि वनशालिनि जीवलोके कार्यं कियच् जलधरेर्जलभारणं रहे ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजः स्फुरन् मणिषु याति यथा महत्त्वम् नैवं तु काञ्चशकले किरणाकुलेऽपि मन्ये वरं हरिहरादय एव द्रष्टा दृष्टेषु येषु हृदयं त्वयि तोषमेधि किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनो हरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यः सुतं त्वदुपमं जननी प्रसुप्तः सर्वादिषु दधति भानि सहस्ररश्मिं प्राचीवति जनयति स्फुरदंशुजालम् त्वामामनन्ति मुनयः परमं पुमांस माति
त्यवर्णममलं तमसः परस्तात् त्वामेव संह्यगुपलभ्य जयन्ति मृत्युम् नान्यः शिवः शिवपदस्य मुनीन्द्रपन्तः त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाध्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः बुद्धस्त्वमेव विबुधार्चितबुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात् धातासि धीर शिवमार्गविधेर्विधानात् व्यक्तं तमेव भगवन् पुरुषोत्तमोऽसि तुभ्यं नमः श्रीभुवनार्तिहराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय तुभ्यं नमः श्रीजगतः परमेश्वराय तुभ्यं नमो जिनभवोधदिशोषणाय को विस्मयोऽत्र यदि नाम गुणैरशेषैस्त्वं संश्रितो निरवकाशतया मुनीश दोषैरूपात् विविधाश्रयजातगर्वः स्वप्नान्तरेऽपि न कदाचिदपेक्षितोऽसि उच्चैरशोकतरुसंश्रितमुन्मयुक्ता मा भाति रूपममलं भवतो नितान्तम् स्पष्टोल्लसत् किरणमस्ततमोवितार्णम् बिम्बं रवेरिव पयो दर्पार्श्ववर्ती सिंहासने मणिमयूखशिखाविचित्रे विभ्राजते तव वपुः कलकावदातम् बिम्बं वियत् विलसदंशुलतावितार्णम् तुङ्गोदयाद्रिशिरसि वसहस्ररश्मिम् कुन्दावदात् चलचामरचारुशोभम् विभ्राजते तव वपुः कलधौतकान्तम् उद्यच्छशाङ्क शुचिनिर्झरवारिदाः मुच्चैस्तटं सुरगिरिरिव
शातकौम्भम् छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चैस्थितं सहितभानुकरप्रतापम् मुक्ताफलप्रकरजालविवृद्धशोभम् प्रख्यापयत् त्रिजगतः परमेश्वरत्वम् गम्भीरताररवपूरितदिग्विभागस् त्रैलोक्यलोकशुभसङ्गमभूतिदक्षः सद्धर्मराज जयघोषनघोषकः सन् के धुन्धुभिर्ध्वनति ते यशसः प्रवादी मन्दारसुन्दरनमेरुसुपारिजात सन्तानकाधिकुसुमोत्करवृष्टिरुत्था गन्धोदबिन्दु शुभमन्दमरुत्प्रपाता दिव्यादिवः पतति ते वचसां ततिर्वा शुम्भत्प्रभावलय भूरिविभाविभोस्ते लोकत्रये द्युतिमतां द्युतिमाक्षिपन्ति प्रोद्यदिवाकर निरन्तरभूरिसङ्ख्या दीप्त्याजयत्यपि निशामपि सोमसौम्या स्वर्गापवर्गगममार्गविमार्गनिष्ठ सद्धर्मतत्त्वकथनै कपटुस्त्रीलोक्या दिव्याध्वनिर्भवति ते विशदार्थसर्व भाषा स्वभावपरिणामगुणैः प्रयोज्यः उन्निन्द्रहेमनवपङ्कजपुञ्जकान्ति पर्युल्लसन् नखमयूखशिखाभिरामौ पादौ पदानि तव यत्र जिनेन्द्रधत्तः पद्मानि तत्र विबुधः परिकल्पयन्ति इत्थं यथा तव विभूतिरभूजिनेन्द्रम् धर्मोपदेशनविधौ न तथा परस्य यादृक्प्रभा दिनकृतः प्रहतान्तकारा तादृक्कुतो ग्रहगणस्य विकासिनोऽपि स्योतन्मदाविलविलोलकपोलमूल मत्तभ्रमरणादविवृद्धकोपम्
दृष्ट्वा भयं भवति नो भवदाश्रितानां भिन्नेव कुम्भगलदुज्ज्वलशोणिताक्त मुक्ताफल प्रकरभूषितभूमिभागः बद्धक्रमः क्रमगतं हरिणाधिपोऽपि नाक्रामति क्रमयुगाचलसंश्रितं ते कल्पान्तकालपवनो धतवह्निकल्पम् दावानलं ज्वलितमुज्ज्वलमुज्ज्वलिङ्गम् विश्वं जिगत्सुमिव सम्मुखमापतन्तम् त्वन्नामकीर्तनजलं शमयध्वशेषम् रक्तेशनं समदकोकिलकण्ठनीलम् क्रोधोदतं फणिनमुत्फणमापतन्तम् आक्रामति क्रमयुगेन निरस्तशङ्खस्त्वन्नामना गदमनि हृदयस्य पुंसः वल्गत्तुरङ्गगजगर्जितभीमनाद माजौ बलं बलवतामपि भूपतीना उद्यद्दिवाकरमयूखशिखापवेथम् त्वत्कीर्तनातमैवाशुभिदामुपैति कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारतरणा तुरयोधभीमे युद्धे जयं विजितदुर्जय त्वत्पादपङ्कजवना श्रयिणो लभन्ते अम्भोनिधौ शुभितभीषणनक्रचक्रम् पाठीनपीठभयदोल्वरवादवाग्नौ रङ्गतरङ्गशिखरस्थितयानपात्रास्त्रासं विहाय भवतः स्मरणाद्व्रजन्ति उद्भूतभीषणजलोधरभारभूग्नाः शोचां दशामुपगताश्च्युतजीविताशः त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपाः आपाडकण्ठमुरुशृङ्खलवेष्टिताङ्ग गाढन् बृहन् निगडकोटिनिहृष्टजङ्गः
त्वन्नाममन्त्र मनिषां मनुजः स्मरन्तः सद्यः स्वयं विगतबन्धभया भवन्ति मत्तत्त्विपेन्द्रमृगराजदवानलाहि सङ्ग्रामवारिधि महोदरबन्दनोत्थम् तस्याशुनाशमुपयाति भयं भियेव यस्तावकं स्तवमिमं मतिमानधीते स्तोत्रस्रजं तव जिनेन्द्रगुणैर्निबद्धा भक्त्या मया